नमस्कार मित्रों, नवरात्रि के आठवें दिन महागौरी माता की पूजा की जाती है। देवी महागौरी करुणा, पवित्रता और शांति की देवी हैं। ऐसा माना जाता है कि जो लोग माता महागौरी के स्तोत्र, मंत्र, ध्यान और आरती गाते हैं और नवरात्रि के आठवें दिन नवरात्रि कथा सुनते हैं, उनके असंभव कार्य भी संभव हो जाते हैं। समस्त पापों का नाश होता है, सुख और सौभाग्य की प्राप्ति होती है, उनकी सभी मनोकामनाएं पूरी होती हैं। आज इस वीडियो में हम माँ गौरी के मंत्र, प्रार्थना, स्तुति, ध्यान, स्तोत्र, कवच का पाठ करेंगे। तो आइए हम पाठ शुरू करते हैं। ओम देवी महागौराय नमः। प्रार्थना। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचि महागौरी शुभम दद्यान महादेव प्रमोददा। स्तुति। या देवी सर्वभूतेषु मां महागौरी रूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। ध्यान। वंदे वाञ्छित कामार्थे चंद्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थितां अष्टमं महागौरी त्रिनेत्रां वाराभीतकरां त्रिशूलडमरुधरां महागौरी भजेम। पटाम्बरं परिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लवण्यां मृणालां चन्दनं गन्धलिप्तां। स्तोत्र। सर्वसंकटहंत्री त्वही धन ऐश्वर्य प्रदायनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणाम्यहं। सुख शांति दात्री धन धान्य प्रदायिनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणाम्यहं। त्रैलोक्यमङ्गलं त्वहिं तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणाम्यहं। कवच। ओंकारः पातु सरसो मा ह्रीं बीजं मा हृदयो क्लीं बीज सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोतचिबकु फट् पातु स्वाहा मा सर्ववदनो। ओम देवी महागौराय नमः। प्रार्थना। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचि महागौरी शुभम दद्यान महादेव प्रमोददा। स्तुति। या देवी सर्वभूतेषु मां महागौरी रूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। ध्यान। वंदे वाञ्छित कामार्थे चंद्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थितां अष्टमं महागौरी त्रिनेत्रां वाराभीतकरां त्रिशूलडमरुधरां महागौरी भजेम। पटाम्बरं परिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लवण्यां मृणालां चन्दनं गन्धलिप्तां। स्तोत्र। सर्वसंकटहंत्री त्वही धन ऐश्वर्य प्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणाम्यहं। सुख शांति दात्री धन धान्य प्रदायिनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणाम्यहं। त्रैलोक्यमङ्गलं त्वहिं तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणाम्यहं। कवच। ओंकारः पातु सरसो मा ह्रीं बीजं मा हृदयो क्लीं बीज सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोत चिबकु फट पातु स्वाहा मा सर्ववदनो। ॐ देवी महागौराय नमः। प्रार्थना। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचि महागौरी शुभं दद्यान् महादेव प्रमोददा। स्तुति। या देवी सर्वभूतेषु मां महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ध्यान। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वाराभीतकरां त्रिशूलडमरुधरां महागौरी भजेम। पटाम्बरं परिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लवण्यां मृणालां चन्दनं गन्धलिप्तां। स्तोत्र। सर्वसंकटहंत्री त्वही धन ऐश्वर्य प्रदायनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणाम्यहं। सुख शांति दात्री धन धान्य प्रदायनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणाम्यहं। त्रैलोक्यमङ्गलं त्वहिं तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणाम्यहं। कवच। ओंकारः पातु सरसो मा ह्रीं बीजं मा हृदयो क्लीं बीज सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोत चिबकु फट पातु स्वाहा मा सर्ववदनो। ॐ देवी महागौराय नमः। प्रार्थना। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचि महागौरी शुभं दद्यान् महादेव प्रमोददा। स्तुति। या देवी सर्वभूतेषु मां महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ध्यान। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वाराभीतकरां त्रिशूलडमरुधरां महागौरी भजेम। पटाम्बरं परिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लवण्यां मृणालां चन्दनं गन्धलिप्तां। स्तोत्र। सर्वसंकटहंत्री त्वही धन ऐश्वर्य प्रदायनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणाम्यहं। सुख शांति दात्री धन धान्य प्रदायनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणाम्यहं। त्रैलोक्यमङ्गलं त्वहिं तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणाम्यहं। कवच। ओंकारः पातु सरसो मा ह्रीं बीजं मा हृदयो क्लीं बीज सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोत चिबकु फट पातु। स्वाहा मा सर्ववदनो। ॐ देवी महागौराय नमः। प्रार्थना। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचि महागौरी शुभं दद्यान् महादेव प्रमोददा। स्तुति। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ध्यान। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वाराभीतकरां त्रिशूलडमरुधरां महागौरी भजेम। पटाम्बरं परिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जिरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लवण्यां मृणालां चन्दनं गन्धलिप्तां। स्तोत्र। सर्वसंकटहंत्री त्वही धन ऐश्वर्य प्रदायनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणाम्यहं। सुख शांति दात्री धन धान्य प्रदायिनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणाम्यहं। त्रैलोक्यमङ्गलं त्वहिं तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणाम्यहं। कवच। ओंकारः पातु सरसो मा ह्रीं बीजं मा हृदयो क्लीं बीज सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोतचिबकु फट् पातु स्वाहा मा सर्ववदनो। ॐ देवी महागौराय नमः। प्रार्थना। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचि महागौरी शुभं दद्यान् महादेव प्रमोददा। स्तुति। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ध्यान। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वाराभीतकरां त्रिशूलडमरुधरां महागौरी भजेम। पटाम्बरं परिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जिरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लवण्यां मृणालां चन्दनं गन्धलिप्तां। स्तोत्र। सर्वसंकटहंत्री त्वही धन ऐश्वर्य प्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणाम्यहं। सुख शांति दात्री धन धान्य प्रदायिनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणाम्यहं। त्रैलोक्यमङ्गलं त्वहिं तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणाम्यहं। कवच। ओंकारः पातु सरसो मा ह्रीं बीजं मा हृदयो क्लीं बीज सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोतचिबकु फट् पातु स्वाहा मा सर्ववदनो। ॐ देवी महागौराय नमः। प्रार्थना। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचि महागौरी शुभं दद्यान्। महादेव प्रमोददा। स्तुति। या देवी सर्वभूतेषु मां महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ध्यान। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वाराभीतकरां त्रिशूलडमरुधरां महागौरी भजेम। पटाम्बरं परिधानां मृदुभास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लवण्यां मृणालां चन्दनं गन्धलिप्तां। स्तोत्र। सर्वसंकटहंत्री त्वही धन ऐश्वर्य प्रदायनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणाम्यहं। सुख शांति दात्री धन धान्य प्रदायिनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणाम्यहं। त्रैलोक्यमङ्गलं त्वहिं तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणाम्यहं। कवच। ओंकारः पातु सरसो मा ह्रीं बीजं मा हृदयो क्लीं बीज सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोतचिबकु फट पातु स्वाहा मा सर्ववदनो। ॐ देवी महागौराय नमः। प्रार्थना। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचि महागौरी शुभं दद्यान् महादेव प्रमोददा। स्तुति। या देवी सर्वभूतेषु मां महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ध्यान। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वाराभीतकरां त्रिशूलडमरुधरां महागौरी भजेम। पटाम्बरं परिधानां मृदुभास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लवण्यां मृणालां चन्दनं गन्धलिप्तां। स्तोत्र। सर्वसंकटहंत्री त्वही धन ऐश्वर्य प्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणाम्यहं। सुख शांति दात्री धन धान्य प्रदायिनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणाम्यहं। त्रैलोक्यमङ्गलं त्वहिं तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणाम्यहं। कवच। ओंकारः पातु सरसो मा ह्रीं बीजं मा हृदयो क्लीं बीज सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोतचिबकु फट पातु स्वाहा मा सर्ववदनो। ॐ देवी महागौराय नमः। प्रार्थना। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचि महागौरी शुभं दद्यान् महादेव प्रमोददा। स्तुति। या देवी सर्वभूतेषु मां महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ध्यान। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीम्। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वाराभीतकरां त्रिशूलडमरुधरां महागौरी भजेम। पटाम्बरं परिधानां मृदुभास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लवण्यां मृणालां चन्दनं गन्धलिप्तां। स्तोत्र। सर्वसंकटहंत्री त्वही धन ऐश्वर्य प्रदायनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणाम्यहं। सुख शांति दात्री धन धान्य प्रदायिनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणाम्यहं। त्रैलोक्यमङ्गलं त्वहिं तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणाम्यहं। कवच। ओंकारः पातु सरसो मा ह्रीं बीजं मा हृदयो क्लीं बीज सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोत चिबकु फट पातु स्वाहा मा सर्ववदनो। ॐ देवी महागौराय नमः। प्रार्थना। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचि महागौरी शुभं दद्यान् महादेव प्रमोददा। स्तुति। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ध्यान। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वाराभीतकरां त्रिशूलडमरुधरां महागौरी भजेम। पटाम्बरं परिधानां मृदुभास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लवण्यां मृणालां चन्दनं गन्धलिप्तां। स्तोत्र। सर्वसंकटहंत्री त्वही धन ऐश्वर्य प्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणाम्यहं। सुख शांति दात्री धन धान्य प्रदायिनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणाम्यहं। त्रैलोक्यमङ्गलं त्वहिं तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणाम्यहं। कवच। ओंकारः पातु सरसो मा ह्रीं बीजं मा हृदयो क्लीं बीज सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोत चिबकु फट पातु स्वाहा मा सर्ववदनो। ॐ देवी महागौराय नमः। प्रार्थना। श्वेते वृषेशमारूढ़ा श्वेतांबरधरा शुचि महागौरी शुभं दद्यान् महादेव प्रमोददा। स्तुति। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ध्यान। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां। वाराभीतकरां त्रिशूलडमरुधरां महागौरी भजे। पटाम्बरं परिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लवण्यां मृणालां चन्दनं गन्धलिप्तां। स्तोत्र। सर्वसंकटहंत्री त्वही धन ऐश्वर्य प्रदायनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणाम्यहं। सुख शांति दात्री धन धान्य प्रदायिनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणाम्यहं। त्रैलोक्यमङ्गलं त्वहिं तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणाम्यहं। कवच। ओंकारः पातु सरसो मा ह्रीं बीजं मा हृदयो क्लीं बीज सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मा नेत्रं घ्राणो कपोत चिबकु फट पातु स्वाहा मा सर्ववदनो।